वां ह्रीं ॐ वागधीश्वरी क्रां ह्रीं ह्रूं कालिका देवी शां श्रीं शुं मे शुभम् कुरु हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनी ह्रां ह्रीं ह्रूं भैरवी भद्रे भवान्यै ते नमो नमः अङ्कं चं तं तं पं यं शं ह्रीं धूं ऐं ह्रीं हं शं धियाग्रम् त्रोटय त्रोटय दीप्तम् कुरु कुरु स्वाहा वां ह्रीं ॐ पार्वती पूर्णा हां ह्रीं ॐ खेचरी तथा सां श्रीं सूं सप्तशती देव्या मन्त्रसिद्धिम् कुरुष्व मे इदम् तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् कोपितम् रक्ष पार्वती यस्तु कुञ्जिकया देवी हीना